को दंड ज्येष्ठा नक्षत्रे मंडम गुडीपुरोद्भवम् चोलोर्व्याम वनमालांशम भक्तांग्रिरेणुमाश्रये तमेव मत्वा परवासुदेवं रंगेशयं राजवदर्हणीयं प्रबोधकीं यो कृतसूक्तिमाला भक्तांग्रिरेणु भगवन्तमीडे लोलक्षितौ धनुषि मासि महेन्द्र तारे प्रादुर्बभूव मुरभे द्वनमालिकांशः यो रंगिकेलिमुख ऊर्ध्वशिखो द्विजेन्द्रः भक्तांग्रिरेणु चरणौ शरणं प्रपद्ये यः श्रीचमूपतिपदाब्जवसन्तवायो प्रध्वस्तजीर्णविषयाभिनिवेशपत्रः प्राप्ताच्युताङ्घ्रिनवपत्रफलादिशाखी भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये यन्मानसं भगवतः प्रियपुष्पवाटीं सर्वोन्द्रियैशुचि सुहृद्भिरिवात्मदासैः तेने पुपोष परिपालयते स्म नित्यं भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये यो हर्निशं सुमनसां मनसां मनोज्ञां श्रीरङ्गिणः प्रियतमां शबलां विशालां कण्ठे सुगुम्फ्य परिधापयते स्म मालां भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये नाराध्यरङ्गिचरणावपि देवकन्या मृग्यामरैः सुकृतभूरि परिश्रमापि प्रष्टुं क्षमानवरवर्णितमत्त्वमस्य भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये योटव्यटोकपटसाधुरिवर्ष्यष्टङ्गो झञ्झानिले तमसि वाति निशि प्रचण्डे देव्या स्वधर्म सुवशो बभूव भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये रङ्गेश्वराङ्घ्रिवरया वरयामरीणां देव्या विमोहितघिया सुधियाधिहन्ता नास्मारियेन मदनारि महाघहारी भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये प्रेष्ठाहृता सुवसुधामनिकुञ्चिताङ्घ्रिः दृष्टो मया सधवयार्द्रदृशैकवस्त्रः द्वारे स्वपन्निजसुतः कुपथोऽपि हार्दीन् भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये
पीडितमानसेन आत्मार्थकाञ्चनघटादिधनव्ययेन यत्सौख्यसाधनमकारिरमासखेन भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये। इत्थं तु यत्प्रणयनाट्यमनादिरङ्गी रङ्गे प्रदर्श्य च जनान् कमलान्तरङ्गी तं तां पुनः स्वसदृशं स्वदृशीं च चक्रे भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये। संच्छिन्नमोहरशनो भगवत्कृपासे रासे दिवांशिवतमां पदवी स्वकीयाम् भक्ताङ्घ्रिघूलिकृतभूरि महाभिषेकः भक्ताङ्घ्रिरेणुचरणौ शरणं प्रपद्ये। आवेश एष भगवद्वसुदेवसूनो कुब्जैव सावरवशादिहवस्तुतोऽभूत् तस्मान्न पुण्यचरितेऽत्र कुतर्कवासः भक्ताङ्घ्रिरेणुचरणौ शरणं प्र